निर्विष्ट विषय स्नेह सदशांत मुपेयिवान आसीदासन्न निर्वाण प्रदीपार्चिरिवोषसि तम कर्णमूलमागत्य रामे श्रीर्न्यस्यतामिति कैकेयी शंकयेवाह फलितच्छद्मनाजरा सा पौरान् पौरकान्तस्य रामस्याभ्युदयश्रुतिः प्रत्येकं ह्लादयाञ्चक्रे कुल्येवोद्यानपादपान् तस्याभिषेकसंभारं कल्पितं क्रूरनिश्चया दूषयामास कैकेयी शोकोष्णैः पार्थिवाश्रुभिः सा किलाश्वासिता चण्डी भर्त्रा तत्संश्रुतौ वरौ उद्ववामेन्द्रसिक्ता भूर्बिलमग्ना विवोरगौ तयोश्चतुर्दशैकेन रामं प्राव्राजयत्समाः द्वितीयेन सुतस्यैच्छद्वैधव्यैकफलां श्रियं पित्रा दत्ताम्रुदं रामः प्राङ्महीं प्रत्यपद्यत पश्चाद्वनाय गच्छेति तदाज्ञां मुदितो ग्रहीत् दधतो मङ्गलक्षौमे वसानस्य च वल्कले ददृशुर्विस्मितास्तस्य मुखरागं समं जनाः स सीतालक्ष्मणसखः सत्याद्गुरुमलोपयन् विवेशदण्डकारण्यं प्रत्येकं च सतां मनः राजापि तद्वियोगार्तस्मृत्वा शापं स्वकर्मजम् शरीरत्यागमात्रेण शुद्धिलाभममन्यत विप्रोषितकुमारं तद्राज्यमस्तमितेश्वरं रन्ध्रान्वेषणदक्षाणां द्विषामामिषतां ययौ अथानाथाः प्रकृतयो मातृबन्धुनिवासिनं मौलैरानाययामासुर्भरतं स्तम्भिताश्रुभिः श्रुत्वा तथाविधं मृत्युं कैकेयी तनयः पितुः मातुर्न केवलं स्वस्याश्रियोऽप्यासीत् पराङ्मुखः ससैन्यश्चान्वगाद्रामं दर्शितानाश्रमालयैः तस्य पश्यन् स सौमित्रेः उदश्रुर्वसतिद्रुमान् चित्रकूटवनस्थञ्च कथितस्वर्गतिर्गुरोः लक्ष्म्या निमन्त्रयाञ्चक्रे तमनुच्छिष्टसम्पदा स हि प्रथमजे तस्मिन् अकृतश्रीपरिग्रहे परिवेत्तारमात्मानं मेने स्वीकरणाद्भुवः तमशक्यमपाक्रष्टुं निदेशात् स्वर्गिणः पितुः ययाचे पादुके पश्चात् कर्तुं राज्याधिदेवते सविसृष्टस्तथेत्युक्त्वा भ्रात्रा नैवाविशत्पुरीं नन्दिग्रामगतस्तस्य राज्यं न्यासमिवाभुनक् दृढभक्तिरिति ज्येष्ठे राज्यतृष्णापराङ्मुखः मातुः पापस्य भरतः प्रायश्चित्तमिवाकरोत् रामोऽपि सह वैदेह्या वने वन्येन वर्तयन् चचारसानुजः शान्तो वृद्धे क्ष्वाकुव्रतं युवा प्रभावस्तम्भितच्छायमाश्रितः स वनस्पतिं कदाचिदङ्के सीतायाः शिष्ये किञ्चिदिव श्रमात् ऐन्द्रिः किल नखैस्तस्या विददारस्तनौ द्विजः प्रियोपभोगचिह्नेषु पौरो भाग्यमिवाचरन् तस्मिन्नास्थदिशीकास्त्रं रामो रामावबोधितः आत्मानं मुमुचे तस्मादेकनेत्रव्ययेन सह रामस्त्वासन्न देशत्वात् भरतागमनं पुनः आशङ्क्योत्सुकसारङ्गां चित्रकूटस्थलीं जहौ प्रययावातिथेयेषु वसन् ऋषिकुलेषु सह दक्षिणां दिशं वृक्षेषु वार्षिकेष्विव भास्करः बभौ तमनुगच्छन्ती विदेहाधिपतेः सुता प्रतिषिद्धापि कैकेय्या लक्ष्मीरिव गुणोन्मुखी अनसूयाति सृष्टेन पुण्यगन्धेन काननं सा चकाराङ्गरागेण पुष्पोच्चलितषट्पदं
सन्ध्याभ्रकपिशस्तस्य विराधो नाम राक्षसः अतिष्ठन्मार्गमावृत्य रामस्येन्दोरिवग्रहः सजहारतयोर्मध्ये मैथिलीं लोकशोषणः नभो नभस्य योर्वृष्टिम् अवग्रह इवान्तरे तं विनिष्पिष्य काकुत्स्थौ पुरा दूषयति स्थलीं गन्धेनाशुचि नाचेति वसुधायां निचख्नतुः पञ्चवट्यां ततो रामः शासनात् कुम्भजन्मनः अनपोढस्थितिस्तस्थौ विन्ध्याद्रिः प्रकृताविव रावणावरजा तत्र राघवं मदनातुरा अभिपेदे निदाघार्ता व्यालीव मलयद्रुमम् सा सीता सन्निधावेव तं बभ्रे कथितान्वया अत्यारूढो हि नारीणामकालज्ञो मनोभवः कलत्रवानहं बाले कनीयां संभजस्व मे इति रामो वृषस्यन्तीं वृषस्कन्धशशासताम् ज्येष्ठाभिगमनात् पूर्वं तेनाप्यनभिनन्दिता सा भूद्रामाश्रया भूयो नदीवोभयकूलभाक् संरम्भं मैथिलीहासः क्षणसौम्यां निनायतां निवातस्तिमितां वेलां चन्द्रोदय इवोदधेः फलमस्योपहासस्य सद्यः प्राप्स्यसि पश्य मां मृग्याः परिभवो व्याघ्र्याम् इत्यवेहि त्वया कृतम् इत्युक्त्वा मैथिलीं भर्तुरङ्के निविशतीं भयात् रूपं शूर्पणखा नाम्नः सदृशं प्रत्यपद्यत लक्ष्मणः प्रथमं श्रुत्वा कोकिला मञ्जुवादिनीं शिवाघोरस्वनां पश्चाद्बुबुधे विकृते तितां पर्णशालामथ क्षिप्रं विकृष्टासि प्रविश्य सः वैरूप्यपौनरुक्त्येन भीषणां तामयोजयत् सा वक्रनकधारिण्या वेणुकर्कशपर्वया अङ्कुशाकारयाङ्गुल्या तावतर्चयत् अम्बरे प्राप्य चाशुजनस्थानं खरादिभ्यस्तथाविधम् रामोपक्रममाचख्यौ रक्षः परिभवं नवम् मुखावयवलूनां तां नैरृता यत्पुरोदधुः रामाभियायिनां तेषां तदेवाभूदमङ्गलम् उदायुधानापततस्तान् दृप्तान् प्रेक्ष्य राघवः निदधे विजयाशंसां चापे सीतां च लक्ष्मणे एको दाशरथिः कामं यातु धाना सहस्रशः ते तु यावन्त एवाजौ तावांश्च ददृशे सतैः असज्जनेन काकुत्स्थः प्रयुक्तमथ दूषणम् न च क्षमे शुभाचारः सदूषणमिवात्मनः तं शरैः प्रतिजग्राह खरत्रिशिरसौच्चसः क्रमशस्ते पुनस्तस्य चापात् सममिवोद्ययुः तैस्त्रयाणां शितैर्बाणैर्यथा पूर्वविशुद्धिभिः आयुर्देहातिगैः पीतं रुधिरं तु पतत्रिभिः तस्मिन् रामशरोत्कृत्ते बले महति रक्षसाम् उत्थितं ददृशेऽन्यच्च कबन्धेभ्यो न किञ्चन सा बाणवर्षिणं रामं योधयित्वा सुरद्विषाम् अप्रबोधाय सुष्वाप गृध्रच्छायेव रूथिनी राघवास्त्रविदीर्णानां रावणं प्रतिरक्षसाम् तेषां शूर्पणखैवैका दुष्प्रवृत्तिहराभवत् निग्रहात्स्वसुराप्तानां वधाच्च धनदानुजः रामेण निहितं मेने पदं दशसुमूर्धसु रक्षसा मृगरूपेण वञ्चयित्वा स राघवौ जहारसीतां पक्षीन्द्रप्रयासक्षणविघ्नितः तौ सीतान्वेषिणौ गृध्रं लूनपक्षमपश्यतां प्राणैर्दशरथप्रीतेरनृणं कण्ठवर्तिभिः स रावणहृतां ताभ्यां वचसा चष्टमैथिलीम् आत्मनः सुमहत्कर्म व्रणैरावेद्य संस्थितः
तयोस्तस्मिन्नवीभूत पितृव्यापत्तिशोकयोः पितरीवाग्निसंस्कारात् परा ववृतिरे क्रियाः वधनिर्धूतशापस्य कबन्धस्योपदेशतः मुमूर्च्छसख्यं रामस्य समानव्यसने हरौ सहत्वाबालिनं वीरस्तत्पदे चिरकाङ्क्षिते धातोस्थानैवादेशं सुग्रीवं सन्न्यवेशयत् इतस्ततश्च वैदेहीमन्वेष्टुं भर्तृचोदिताः कपयश्चेरुरार्तस्य रामस्येव मनोरथाः प्रवृत्तावुपलब्धायां तस्याः सम्पातिदर्शनात् मारुतिस्सागरं तीर्णः संसारमिम निर्ममः दृष्टा विचिन्वता तेन लङ्कायां राक्षसीवृता जानकी विषवल्लीभिः परीतेव महौषधिः तस्यै भर्तुरभिज्ञानमङ्गुलीयं ददौ कपिः प्रत्युद्गतमिवानुष्णैस्तदानन्दाश्रुबिन्दुभिः निर्वाप्य प्रियसन्देशैः सीतामक्षवधोद्धतः सददाह पुरीं लङ्कां क्षणसोढारि निग्रहः प्रत्यभिज्ञानरत्नञ्च रामायादर्शयत्कृती हृदयं स्वयमायातं वैदेह्या इव मूर्तिमत् सप्रापहृदयन्यस्तमणिस्पर्शनिमीलितः अपयोधरसंसर्गां प्रियालिङ्गननिर्वृतिं श्रुत्वा रामः प्रियोदन्तं मेने तत्सङ्गमोत्सुकः महार्णवपरिक्षेपं लङ्कायाः परिखालघुं सप्रतस्थेरिनाशाय हरिसैन्यैरनुद्रुतः न केवलं भुवः पृष्ठे व्योम्निसंबाधवर्तिभिः निविष्टमुदधेः कूले तं प्रपेदे विभीषणः स्नेहाद्राक्षसलक्ष्म्येव बुद्धिमाविश्य चोदितः तस्मै निशाचरैश्वर्यं प्रतिशुश्रावराघवः काले खलु समारब्धाः फलं बध्नन्ति नीतयः ससेतुं बन्धयामास प्लवगैर्लवणाम्भसि रसातलादिवोन्मग्नं शेषं स्वप्नाय शार्ङ्गिणः तेनोत्तीर्य पथालङ्कां रोधयामास पिङ्गलैः द्वितीयं हेम प्राकारं कुर्वद्भिरिव वानरैः रणः प्रववृते तत्र भीमः प्लवगरक्षसां दिग्विजृम्भितकाकुत्स्थपौलस्त्यजय घोषणः पादपाविद्धपरिघः शिलानिष्पिष्टमुद्गरः अतिशस्त्रनखन्यासशैलरुग्नमतङ्गजः अथ रामशिरश्छेददर्शनोद्भ्रान्तचेतनां सीतां मायेति शंसन्ती त्रिजटा समजीवयत् कामं जीवति मेनाथ इति सा विजहौ शुचं प्राङ्मत्वा सत्यमस्यान्तं जीवितास्मीति लज्जितां गरुडापातविश्लिष्टमेघनादास्त्रबन्धनः दाशरथ्योः क्षणक्लेशस्वप्नवृत्तैवाभवत् ततो बिभेदपौलस्त्यः शक्त्या वक्षसि लक्ष्मणं रामस्त्वनाहतोऽप्यासीद् विदीर्णहृदयः शुचा समारुतिसमानीतमहौषधिहतव्यथः लङ्कास्त्रीणां पुनश्चक्रे विलापाचार्यकं शरैः सनादं मेघनादस्य धनुश्चेन्द्रायुधप्रभम् मेघस्येव शरत्कालो न किञ्चित् पर्यशेषयत् कुम्भकर्णः कपीन्द्रेण तुल्यावस्थस्वसुःकृतः रुरोधरामं शृङ्गीव टङ्कच्छिन्नमनःशिलः अकाले बोधितो भ्रात्रा प्रियस्वप्नो वृथा भवान् रामेषुभिरितीवासौ दीर्घनिद्रां प्रवेशितः इतराण्यपि रक्षांसि पेतुर्वानरकोटिषु रजांसि समरोत्थानि तच्छोणितनदीष्विव निर्ययावथ पौलस्त्यः पुनर्युद्धाय मन्दिरात् अरावणमरामं वा जगदद्येति निश्चितः रामं पदातिमालोक्य लङ्केशं च वरूथिनं हरियुग्यं रथं तस्मै प्रजिघाय पुरन्दरः
तमाधूतध्वजपटं व्योम गंगोर्मिवायुभिः देवसूतभुजालम्बी जैत्रमध्यास्तराघवः मातलिस्तस्य माहेन्द्रमामुमोचतनुच्छदम् यत्रोत्पलदलक्लैब्यमस्त्राण्यापुस्सुरद्विषाम् अन्योन्यदर्शनप्राप्तविक्रमावसरं चिरात् रामरावणयोर्युद्धं चरितार्थमिवाभवत् भुजमूर्धोरुबाहुल्यादेकोऽपि धनदानुजः ददृशे ह्ययथा पूर्वो मातृवंश इव स्थितः जेतारं लोकपालानां स्वमुखैरर्चितेश्वरं रामस्तुलितकैलासमरातिं बह्वमन्यत तस्य स्फुरति पौलस्त्यः सीतासङ्गमशंसिनि निचखानाधिकक्रोधशरं सव्येतरे भुजे रावणस्यापि रामास्तो भित्त्वा हृदयमाशुगः विवेशभुवमाख्यातुमुरगेभ्य इव प्रियम् वचसैव तयोर्वाक्यमस्त्रमस्त्रेण निघ्नतोः अन्योन्यजयसंरम्भो ववृधेवादिनोरिव विक्रमव्यतिहारेण सामान्याभूद्वयोरपि जयश्रीरन्तरावेदिर्मत्तवारणयोरिव कृतप्रतिकृतप्रीतैस्तयोर्मुक्तां सुरासुरैः परस्परशरव्रातैः पुष्पवृष्टिं न सेहिरे अयशङ्कुचितां रक्षशतघ्नीमथ शत्रवे हृतां वैवस्वतस्येव कूटशाल्मलिमक्षिपत् राघवोरथमप्राप्तां तामाशां च सुरद्विषाम् अर्धचन्द्रमुखैर्बाणैश्चिच्छेदकदलीसुखम् अमोघं सन्दधे चास्मै धनुष्येकधनुर्धरः ब्राह्ममस्त्रं प्रियाशोकशल्यनिष्कर्षणौषधम् तद्व्योम्निशतधाभिन्नं ददृशे दीप्तिमन्मुखम् वपुर्महोरगस्येव कराळफणमण्डलम् तेन मन्त्रप्रयुक्तेन निमेषार्धादपातयत् स रावणशिरः पङ्क्तिम् अज्ञातव्रणवेदनाम् बालार्कप्रतिमेवाप्सु वीचिभिन्नापतिष्यतः रराजरक्षः कायस्य कण्ठच्छेदपरम्परा मरुतां पश्यतां तस्य शिरांसि पतितान्यपि मनो नातिविशश्वास पुनः सन्धानशङ्किनाम् अथ मदगुरुपक्षैर्लोकपालद्विपानाम् अनुगतमलिवृन्दैर्गण्डभित्तीर्विहाय उपनतमणिबन्धे मूर्ध्नि पौलस्त्यशत्रोः सुरभिसुरविमुक्तं पुष्पवर्षं पपात यन्ताहरे सपदि संहृतकार्मुकज्ञम् आपृच्छ्य राघवमनुष्ठितदेवकार्यं नामाङ्करावणशराङ्कितकेतुयष्टिम् ऊर्ध्वं रथं हरिसहस्रयुजं निनाय रघुपतिरपि जातवेदो विशुद्धां प्रगृह्य प्रियां प्रियसुहृति विभीषणे सङ्गमय्य श्रियं वैरिणः रविसुतसहितेन तेनानुयातः स सौमित्रिणा भुजविजितविमानरत्नाधिरूढप्रतस्थे पुरीम्।